संसारे संसरन्तानं सबदुःखविनाशने सतदं मे च भोजङ्गे मारसे न पदने भुजित्वा येचिमे भवामूतकोतमा अजातिमजरा व्याधि अमतं भयं गता एवमादिगुणोपेतम् अनेकगुणसङ्गः ओषधञ्चा इमं मन्तं भोजङ्गा च भनामहे भोजङ्गो सति शङ्खातो दीचयो तथा वीर्यं प्रीतिपसदि भोजङ्गा च तथा परे समादुपेका भोजङ्गा सत्यते ते स बदसिना मुनिना समदकाता भाविता बहुलिकता संवन्ती अभियाय निबाणाय च बोधिया एतेन स च सोत्विते होतु स एकस्मिन् समये नाथो मोगला गिलाने दुःखिते दिश्वा भोजङ्गे स सा तदेशयि ते च तङ्गभिनन्दित्वा रोगामुञ्चीसुतड्कने एतेन स च वाजेन शोतिते होतु शदा एकदाधं राजापि गिलयेनाभिपीलितो चुन्दतेरेण तञ्येव भनापेत्वा न सादरं सम्मोदित्वा न बध तम आवता सितानसो एतेन साचवजेन सोतिते होतु सबदा पहिनातेत आबादा तिन्नानं पी महेसिनं मगाहता किले साव पतानुपतिधं मतं एतेन स च वजेन होतु सबदा